वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वति नमस्तुभ्यं भरते कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ॐ सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। अथ पञ्चमोऽध्यायः विनियोगः। ॐ अस्य श्री उत्तरचरित्रस्य रुद्रऋषिः महासरस्वती देवता अनुष्टुप् छन्दः भीमाशक्तिः भ्रामरी बीजम् सूर्यस्तत्त्वम् सामवेदस्वरूपम् महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः। ध्यानम्। ॐ घण्टाशूलहलानि शङ्खमुसले चक्रम् धनुः सायकम् अस्ताब्जैर्धदधीम् घनान्तविलसच्छीताम् शुतुल्यप्रभाम् गौरीदेहसमुद्भवाम् त्रिजगतामाधारभूताम् महापूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम्। ॐ क्लीं ऋषिरुवाच। Starting from Sindharaji, followed by Sonalaji, then Shantaji, then Geetaji, and finally Renukaji. Twice, Sharanji, or just once? One time is. Okay. अथ पञ्चमोऽध्यायः। ॐ अस्य श्री उत्तरचरित्रस्य रुद्रऋषिः महासरस्वती देवता अनुष्टुप्छन्दः भीमाशक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदस्वरूपम् महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः। ध्यानम्। ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुः सायकम् हस्ताब्जैर्दधतीं घनान्तविलसच्छीतां शुतुल्यप्रभाम् गौरीदेहसमुद्भवान् त्रिजगतामाधारभूतां महापूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम्। ॐ क्लीं ऋषिरुवाच। अथ पञ्चमोऽध्यायः। ॐ अस्य श्री उत्तरचरित्रस्य रुद्रऋषिः महासरस्वती देवता अनुष्टुप्छन्दः भीमाशक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदस्वरूपम् महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः। ध्यानम्। ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुस्सायकम् हस्ताब्जैर्दधतीं घनान्तविलसत्पीतां शुतुल्यप्रभाम्
गौरी देहसमुद्भवां त्रिजगतामाधारभूतां महापूर्वामत्र सरस्वतीमनुभजे दैत्यार्दिनीम्। ॐ क्लीं ऋषिरुवाच। अथ पञ्चमोऽध्यायः। ॐ अस्य श्री उत्तरचरित्रस्य रुद्रऋषिः महासरस्वती देवतानुष्टुप्छन्दः भीमाशक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदस्वरूपं महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः। ध्यानं घण्टाशूलहलानि शङ्खमुसले चक्रं धनुः सायकं हस्ताब्जै दधतीं घनान्तविलसच्छीतांशु तुल्यप्रभां गौरीदेह समुद्भवां जगताम् आधारभूतां महापूर्वामत्र सरस्वतीमनुभजे शुम्भादि दैत्यार्दिनीं ॐ क्लीं ऋषिरुवाच। अथ पञ्चमोऽध्यायः। ॐ अस्य श्री उत्तरचरित्रस्य रुद्रऋषिः महासरस्वती देवता अनुष्टुप्छन्दः भीमाशक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदस्वरूपं महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः। ध्यानम् ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुस्सायकं हस्ताब्जैर्दधतीं घनान्तविलसच्चीतांशु तुल्यप्रभां गौरीदेहसमुद्भवां त्रिजगदाम् आधारभूतां महापूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यादिनीम्। ॐ क्लीं ऋषिरुवाच। ॐ पञ्चमोऽध्यायः। ॐ अस्य श्री उत्तरचरित्रस्य रुद्रऋषिः महासरस्वती देवता अनुष्ठुप्छन्दः भीमाशक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदस्वरूपं महासरस्वती प्रीत्यर्थे उत्तरचरित्र पाठे विनियोगः। ध्यानम् ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुस्सायकं हस्ताब्जै दधतीं घनान्तविलसच्छीतांशु तुल्यप्रभां गौरीदेहसमुद्भवां त्रिजगताम् आधारभूतां महापूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यादिनीम्। ॐ क्लीं ऋषिरुवाच। Number 6. Do you know the name of this chapter? So last chapter was Shakradi Stuti. Deva Shakra is Indra. So Stuti of Devas. They praised Devi. And this chapter is Duta Sambhada. That is the Duta of Shumba and Nishumba, the two Asuras. So that story. And their Duta, their messengers will come and approach Parvati and their dialogue. And before that, is being tortured by Shumba and Nishumba. Then they approach, Devas approach Devi and they praise Devi. Therefore, here you will see the praise of Devi by Devas. That's why Devaha Uchahu it is going to start. So, very nice, simple shlokas. And this chapter is
The bigger one, bigger chapter. It's got 129 shlokas, but it is not really bigger one because you will see the famous shlokas. Namo Devi Mahadevi. Namastasya, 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 Namo Namaha. You see. So it is a simple chapter one. Because of this repetition, the shlokas seem to be many. In fact, the Namastasya, Namastasya, Namastasya also considered to be a shloka. Therefore, it is 129 or so. Otherwise, it is less only. Every shloka at the end you will see Namastasya, Namastasya, Namastasya. Because Namastasya, Namaha, Namastasya considered to be a shloka. So therefore each shloka means, each shloka has got 4 shlokas. Therefore it is 29. So it is a small chapter. Okay, now shloka number 6. तयास्माकं वरो दत्तो यथा पत्सु स्मृता किलाः तयास्माकं वरो दत्तो यथा पत्सु स्मृताखिलाः तयास्माकं वरो दत्तो यथापत्सु स्मृताखिलाः तयास्माकं वरो दत्तो यथापत्सु स्मृताखिलाः तयास्माकं वरो दत्तो यथा पत्सु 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 स्मृताखिलाः भवतां नाशयिष्यामि तत्क्षणात् परमापदः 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 तयास्माकं वरो दत्तो यथा पत्सु स्मृताखिलाः भवतां नाशयिष्यामि तत्क्षणात् परमापदः तयास्माकं वरो दत्तो यथा पत्सु स्मृताखिलाः भवतां नाशयिष्यामि तत्क्षणात् परमापदः तयास्माकं वरो दत्तो यथा पत्सु स्मृताखिलाः भवतां नाशयिष्यामि तत्क्षणात् परमापदः तयास्माकं वरो दत्तो यथा पत्सु स्मृताखिलाः भवतां नाशयिष्यामि तत्क्षणात् परमापदः तयास्माकं वरो दत्तो यथा पत्सु स्मृताखिलाः
भवतां नाशयिष्यामि तत्क्षणात् परमापदः तयास्माकं वरो दत्तो यथा पत्सु स्मृताखिलाः भवतां नाशयिष्यामि तत्क्षणात् परमापदः तयास्माकं वरो दत्तो यथा पत्सु स्मृताखिलाः भवतां नाशयिष्यामि तत्क्षणात् परमापदः तयास्माकं वरो दत्तो यथा पत्सु स्मृताखिलाः भवतां नाशयिष्यामि तत्क्षणात् परमापदः तयास्माकं वरो दत्तो यथा पत्सु स्मृताखिलाः भवतां नाशयिष्यामि तत्क्षणात् परमापदः तयास्माकं वरो दत्तो यथा पत्सु स्मृताखिलाः भवतां नाशयिष्यामि तत्क्षणात् परमापदः तयास्माकं वरो दत्तो यथा पत्सु स्मृताखिलाः भवतां नाशयिष्यामि तत्क्षणात् परमापदः So, Nashayishyami. What tense? First person. What tense? What kala? Future tense. Yeah. Bhavatam. Bhavatam is not Vidya Udati Ekavachanam. Bhavatam, yours. Yours. Paramapadaha. Parama apad. Apad is difficult. Difficulty, adversity. Apatsu. Taya. Varaha dattaha. Asmakam. Asmakam means to us. Who are these us? Deva. Deva says. Deva. Asmakam to us. Devi has given a vara, a boon. So what is the boon they are given to us? The Devas say, Yata apatsu, in times of adversity, apatsu kaleshu, smrtaha, smrtakilaha, in times of smrtaha, smrtakilaha, akilaha, smrta is one, akilaha is separate, another one. So sandhi. So taya asmakam varaha dattaha. Yata apatsu smrta, in terms of adversity, when she is remembered, then she said, Akilaha apadaha tat kshanat nashayishyami bhavatam. All your difficulties, that moment I will destroy. See, a boon has been given to the Devas. Devas said, Paraha asmakam to us. Iti Devas say, Iti Rishi says. These are all Rishi Vacha. So, this boon has been given to Devas. Therefore, what do Devas do when Devas were driven out by this Shumba and Nishumba? They remembered this boon given by Devi. Therefore, they approached the Devi, and therefore Deva Uchadu will come. So, next shloka, shloka number 7. इति कृत्वा मतिं देवा हिमवन्तं नहेश्वरम् इति कृत्वा मतिं देवा हिमवन्तं नहेश्वरम् इति कृत्वा मतिं देवा हिमवन्तन्नगेश्वरम् इति कृत्वा मतिं देवा हिमवन्तन्नगेश्वरम् इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरम् इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरम् इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरम्
इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरम् इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरम् इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरम् इति कृत्वा मतिं देवा हिमवन्तन्नगेश्वरम् इति कृत्वा मतिं देवा हिमवन्तन्नगेश्वरम् जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुवुः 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 इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरम् जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुवुः इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरम् जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुवुः इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरम् जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुवुः इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरम् जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुवुः इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरम् जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुवुः इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरं जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुवुः इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरं जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुवुः इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरम् जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुवुः इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरम् जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुवुः इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरम् जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतिष्ठुवुः इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरम् जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतिष्ठुवुः इति कृत्वा देवाः हिमवन्तं नगेश्वरं जग्मुः जग्मुः इस् गम् धातोः लिट् रूपं they went to Maheshwaram Himavantam Himavan the one or which has got himas no so they went to Himalayas Himavan who is the lord of the Himalayas mountains then Tataha Devim Tataha then after going there not to meet the Himavan but a daughter who is the daughter Parvati Devi Vishnumayam Tatushtuvuhu Vishnumaya. Vishnumaya, the word occurs here. Kerala, the temple is a Vishnumaya temple.
They give some other story also. Vishnumayam Pratushtuvahu. Pratushtuvahu is litlakara of stu dhatu. Stu dhatu praise. Stutihi stotram. Pratushtuvahu litlakara. Bahuvachanam. Devas praised the Devi. So therefore now it's going to begin the praise of Devi. Devas praising the Devi. So Devaha Uchuhu. Uchuhu litlakara. Uvacha Uchutuhu Uchuhu. Deva Uchuhu. Namo Devyai Mahadevyai Shivayai Satatam Namaha. I think the shlokas are simple. We can read both the lines, right? Yes. Yes. Is it okay? Yes. Devahūchuhu Namo Devyai Mahadevyai Shivayai Satatam Namaha Namah Prakrityai Bhadrayai Niyatah Pranatasmatam. देवा ऊचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणतास्मतां देवा ऊचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणतास्मताम् देवा ऊचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै नमः प्रकृत्यै भद्रायै नियताः प्रणतास्मताम् देवा ऊचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणतास्मताम् देवावूचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणतास्मतां नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणतास्मताम् देवा ऊचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणतास्मतां देवा ऊचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणतास्मताम् देवा ऊचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्राय नियता प्रणतास्मताम् देवा ऊचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्राय नियता प्रणतास्मताम् Devyai Namaha. Namaha, the word governs Chaturthi Vibhakti. It's called what Vibhakti? Sundaraji. So the last class. 4-1 No. What Vibhakti is? What type of Vibhakti? Ramaha Lakshmanena Saha Vanam Gacchati. Upapada Vibhakti. The word Namaha governs Devi in Chaturthi. Namaha is therefore Devi Namaha. It's called Upapada. Devi Namaha, Mahadevyai Namaha. Namaskara to salutation to Devi and Mahadevi. Mahadevi means Devanam, Devinam Devi. She is the goddess of her Devanam, goddess of all the Devas. Mahadevi. Maha means not in terms of size. Shiva is Strilinga. Shiva is Akaranta Pullinga. Shiva is Strilinga. Therefore Shiva is auspicious. Satatam Namaha, always. Sada Namaskaraha. Namah Prakrityai, she is Prakriti Maya. He is Bhadraya, auspicious. Therefore, Pranataha Sma.
Pranatasmatam. Therefore, Pranatasmatam. Vayam Pranataha Smatam. Tam Devim Pranataha Sma. Pranataha is what Pratyaya is there. First class we talked about Pranataha, Ta Pratyaya, Pranataha, Ataha, Pra Upasarga, Natvam, Ataha. We remain saluted. We remain saluted to her. Smatam. Ayam Pranataha, Niyataha. Niyataha is in keeping with the protocol. So, Niyataha, Pranataha, Sma. Tam is Tam Devi. We remain saluted to her. Niyataha means Niyamena is out of humility, surrender, Sharanagati. We remain saluted to her. That's shloka number 10. Raudraye namo nityaye gaurye dhatrye namo namaha Jyotsnaye chendurupinyay sukhaye satatan namaha रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततं नमः रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततं नमः रौद्रायै नमो नित्यायै गौर्यै धात्रै नमो नमः ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततं नमः रौद्रायै नमो नित्यायै गौर्यै धात्रै नमो नमः ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततं नमः रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै छेन्दुरूपिण्यै सुखायै सततं नमः रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै छेन्दुरूपायै सुखायै सततं नमः Raudra. Yeah, Sorry, Chandra. I can do. Yes. Okay. रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततं नमः रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततं नमः रौद्राय नमो नित्याय गौरे धात्रे नमो नमः ज्योत्स्नाय चेन्दुरूपिण्ये सुखाय सततं नमः रौद्राय नमो नित्याय गौरे धात्रे नमो नमः ज्योत्स्नाय चेन्दुरूपिण्ये सुखाय सततं नमः Rudra is from the Rudra word. Word Rudra, it is right. Tadita. Rudra Yai. Shrilinga. Rudra. To the one who is terrible, having fierce look. Tasyai Namaha Nitya Yai. She is Nitya. She doesn't change. Changeless Nitya Yai. Gauri. She is Gauri. Gauri. And she is Datri. Jagat Datri. Datriyai Namaha, Datri Shabda. Datra, Pullinga, and from that converted to Shrilinga, Datriyai Namaha. Jyotsna is the moonlight, light of the moon. It's called Jyotsna. Chandrasya Prakashaha Jyotsna. So Jyotsna is, so she has the pleasantness like that of the moon. Hindu Rupini, she is, what do you call it? Hindu is moon. Like Hindu,
It's very cool. Same time appears Rupini. Hindu is moon. Moon stands for beauty. Moon stands for pleasantness. Sukhaye. Therefore, because she is Hindu Rupini, therefore she is Sukhapradaye, Sukhaye. She is Sukhaye, nature of being happy and also gives happiness to others. Sukhaye. Sukhapradaye, Bhaktebhya. Tatatam Namaha, always Namaskara to her. कल्याण्यै प्रणतां वृद्ध्यै सिद्ध्यै कुर्मो नमो नमः नैहृत्यै भूभृतां लक्ष्म्यै शर्वाण्यै ते नमो नमः कल्याण्यै प्रणतां वृद्ध्यै सिद्ध्यै कुर्मो नमो नमः नैऋत्यै भूभृतां लक्ष्म्यै शर्वाण्यै ते नमो नमः कल्याण्यै प्रणतां वृद्ध्यै सिद्ध्यै कुर्मो नमो नमः नैऋत्यै भूभृतां लक्ष्म्यै शर्वाण्यै ते नमो नमः कल्याण्यै प्रणतां वृद्ध्यै सिद्ध्यै कुर्मो नमो नमः नैऋत्यै भूभृतां लक्ष्म्यै शर्वाण्यै ते नमो नमः कल्याण्यै प्रणतां वृद्ध्यै सिद्ध्यै कर्मो नमो नमः नैऋत्यै भूभृतां लक्ष्म्यै शर्वाण्यै ते नमो नमः कल्याण्यै प्रणतावृद्ध्यै सिद्ध्यै कुर्मो नमो नमः नैऋत्यै भूभृतां लक्ष्मी शर्वाण्यै ते नमो नमः कल्याण्यै प्रणतावृद्ध्यै सिद्ध्यै कुर्मो नमो नमः नैऋत्यै भूभृतां लक्ष्म्यै सर्वाण्यै ते नमो नमः कल्याण्यै प्रणतां वृद्ध्यै सिद्ध्यै कुर्मो नमो नमः नैऋत्यै भूभृतां लक्ष्म्यै शर्वाण्यै ते नमो नमः कल्याण्यै प्रणतां वृद्ध्यै सिद्ध्यै कुर्मो नमो नमः नैऋत्यै भूभृतां लक्ष्म्यै शर्वाण्यै ते नमो नमः कल्याणे प्रणतां वृद्ध्यै सिद्ध्यै कूर्मो नमो नमः नैऋत्ये भूभृतां लक्ष्मै शर्वाण्ये ते नमो नमः कल्याण्ये प्रणतां वृद्ध्यै सिद्ध्यै कूर्मो नमो नमः नैऋत्ये भूभृतां लक्ष्मै शर्वाण्ये ते नमो नमः There is another part of Veda, the Kalyani Pranata. Yeah, Mridhya is there. Here it is that Pranata is there. Mm. So Kalyani Namaha. Pranataha Sma. Vayam Smaha. Vayam Sma. Or Pranatam. So it's okay. So Kalyani Namaha. And Kalyani is auspiciousness. All the good. Abhyudaya Nishrayasa. Everything is Bhadram Kalyani. So she is of the form of auspiciousness. And Vriddhi is not Vriddha, it is Vriddhi, Vriddhyai. Vriddhi is prosperity, growth. Vriddha. Vrihi Vriddho, even the Brahma, the word, derived from the Dhatu, Vrihi, it has meaning of Vriddhi. Vriddhi Radej, that is the first sutra. Vriddhi is Mangala Shabda. So Vriddhi means prosperity, growth. Or Vriddhi means that which is not limited. Siddhi is success. Siddhyai. Siddhyai. Kurmaha. Pranataha. Or Pranatam Kurmaha. Iru Namaskara. Vayam Kurmaha. Kurmaha is Kurudat. So Purusha Bhagavachanam. Namo Namaha. Nairutyai. Bhubhratam Lakshmi.
Nirrati is direction. Nairatya is she, the one who destroys, um, who is who is who is a destroyer. She is a destroyer, and she is a Sthiti Karta, Sthiti Kartri, Laya Kartri. She is the Srashtri, Sthiti Kartri, Laya Kartri. So Jagat Kartri, Jagat Laya, Sthiti Kartri, Laya Kartri. So Nairatya is Laya Kartri. Is the destroyer. Bhuvritam. Bhu is Prithvi Vritam, the one who sustains the Bhu. So Bhuvritam, and she is Lakshmi. Lakshmi stands for all sorts of wealth, not only Dhanam, all wealth. Wealth Sharvani. Sharvani, Shivasya Patni Sharvani. Tasya, te is to you, Namaskara, Namo Namaha. The next paragraph. Durgaye, Durgaparaye, Saraye, Sarvakarinyai, Khyatye, Tataiva Krishnaye, Dhumraye, Satatam Namaha. दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्ये ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्ये ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः Durga meaning Durga goddess, but Durga meaning difficulty. Say Durga Suttam. It's called the Durga Suttam because Durga meaning difficulty, meaning is that one shloka is which defines what Durga. What I will tell you. So Durga, Durga also means fort. The one who protects like a fort, protecting from enemies. Similarly, she is the one who protects from all the problems. Therefore, Durga. That itself is given as a name to her, Durga. And Durga Para, she is the one who takes us across this Durga Para, this ocean of samsara, Durga Para, across this samsara or samsara dukkha, Parayatiya. She makes us cross Durga Paragi, Saragi. She is the Sara. Everything else is Asara. Essence of everything is this Tattvam, that is she. Everything is a Tattvam.
Sarvakarinye, she is the one who is the author of everything, created everything. She is the one. Kyatyai. Kyatyai. Sankhya, it's called, Jnanam is called Sankhya in the Eshate Nigita Sankhya Bhakti Yogi to Imam in Gita. So Sankhya Yoga, he says. Sankhya. Sankhya means Jnana. Kya means to tell, and Khyati is knowledge. So Khyati, she is all knowledge and she is Jnana Swarupi. So Khyati Asya Namaskaraha. And Krishna, she is black in color. Krishna is Srilinga. Krishna is another name for Draupadi. He looks, she complexion is black. That's why she is called Krishna. And Krishna is also so bluish, blacky, bluish color. Krishna. Dhumra is also therefore smoky. Dhumra means smoker. So Krishna hi Dhumra hi. The name because of her complexion, the name that itself is given as a name to her. Krishna hi Dhumra hi Satatam Sada Namaskaraha. Ati Somya Tiraudraye Natastasye Namo Namaha. Namo Jagat Pratishthaye Devyai Krityai Namo Namaha. अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः अतिसौम्यातिरौद्राय नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः अतिसौम्यातिरौद्राय नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः Soumya is pleasant. Soumya is Ati Soumya as well as Rudrahi, mixture of both. Ati Soumyati Rudrahi, gentlest of the gentlest and terrible of the terrible. Nataha Vayam Nataha Sma, he remains saluted to her. Nataha Tasyai Namo Namaha Namaskaraha. Jagat Pratishta, she is the one who is the Pratishta Adara, support of this Jagat, Jagataha Pratishta. Jagataha Pratishta is she is the Maya Shakti. Tasyai Devyai Devyai Krityai Namo Namaha. So Jagat Pratishta, she is the Kriti. Kriti means karma, action. She is in the form of Kriya Shakti. So all the Shakti, Kriya Shakti, all Shakti. Kriti is Shakti. All the Shakti, Kriya Shakti, Jnana Shakti, Cha Shakti. Kriti. Kriti means Kriti. Kriti, it is, or Kriti. Can take Rasvanati Shabdavati. Kriti. Krityai. Who is the one who is in the form of karma, action. Action involves all the three Shakti.
First is Jnana Shakti, then Icha Shakti, then Kriya Shakti. First is Jnana. Jnana Vina Icha na bhavati. Icha Vina Kriya na bhavati. So that she is the form of Shakti. To her Namaskaraha. Then from the 14th shloka onwards, second line you will see repetition. So it is first line it is for the Devi who is in the form of whatever it is given. Ya Devi Sarvabhutesh Vishnumaya or Buddhi Rupena, Sputi Rupena, Matru Rupena, all Stuti. Ya Devi Sarvabhuteshu Vishnumayeti Shabdita Namastasye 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 Namo Namaha. या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः Sarvabhuteshu Ya Devi Sa Vishnumaya Iti Shabdita. She is Shabdita. She is known. She is called by the name Vishnumaya. She is the one who resides in all the beings. Antaryami, Antaryamini. That's it. Vishnumaya Iti Shabdita. Sarvabhuteshu Ya Vartate Ya Asti. Yate Sa Vishnumaya Iti Katita Shabdita. To the Namaskara. Namastasya, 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 Namo. Sharanji, Yeah. if I can ask the question, why is Namastasyai considered a separate shloka? It is given as a shloka here, but it is, I think it is mainly for this Chandi Homa they do. So when they offer, for every Namaha they offer Okay. to the Ahuti. Okay. So therefore, when they do each shloka, they say add Namaswaha, Swaha, they say that too. Or Namastasya itself is what it's for the Homa say, or otherwise Namastasya itself is taken as yes, Stuti and Namaskara, therefore it is considered to be a separate shloka. It is all not full shloka. You remember we said Artha shloka Yes. and Yes. quarter, Yes. not even a quarter. It's quarter to the quarter, right? Namastasya, Yes. Namastasya. Yes. Okay. So therefore they are not considered to be the full shloka, Artha shloka. Artha shloka and there are this half of that. Okay. Therefore, only we have 500 and some shlokas only, really speaking, if you take it as an understood.
not 700. If you count this, then it's 700. Okay. Okay. Okay, Sharanji. Thank you. या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः. या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या See this, देवी या देवी सर्वभूतेषु चेतनित्यभिधीयते नमस्तस्यै नमः. One shloka. Then it is repeated three times. Oh. So each one, if you see three times repeated. So that is why it is, instead of repeating the first line, one time it is repeated and three times it is done namaskara. So probably when, like the Dakshinamurti Stotram, when we do Tasmai Shri Gurumurti Namaidu Dakshinamurti Namaidu Namaskara. But in this chapter, when we chant, we do Namaskara. Every time when we say Namastasya, Namastasya, we salute physically. Okay. Maybe for that also it would have been given. One is maybe for Homa's sake, other one is for this. Otherwise, getting these are not one shloka. This is not really one shloka. It is half shloka or half of that point. Okay. Yes. या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु Okay. Please do anything. Okay. Okay, you do Shantaji. Your voice is breaking. Okay. या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी चेतना सर्वभूतेषु Chetana iti abhidiyate, the one who is the form of Chaitanyam, Atma Chaitanya. Chetana iti abhidiyate. Abhidiyate, one who is called by the name Chetana. Chetanam, Chaitanyam. So she is Chaitanyam, Brahma Chaitanyam, Tasyai Namaha. या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः
या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। She who is in the form of Buddhi Shakti, Viveka Shakti, or Namaskara. So only that word alone will change. Buddhi Rupena, Nidra Rupena, Kshudha Rupena. So like in Rudram, it's like Rudram actually. The Namakam is there. Namaskara, Namaha, Namaha. Same thing here also. The Namaskara we do to everything. Sarvatma Bhava, everything is Ishvara. Doing Namaskara. Same thing here also. One is the form of everything. Buddhi, Nidra, sleep, Kshudha, hunger, Chaya. Chaya means shade, Pratibimba. So, reflection. I mean, Chaya is shade. So, the form of reflection, the shade. So, like that, all her forms alone, she is in the form of. Ya Devi Sarvabhuteshu Nidra Rupena Samstita Namastasyai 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 Namo Namaha. Ya Devi Sarvabhuteshu Kshutha Rupena Samstita Namastasyai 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 Namo Namaha. या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। Twice, Sharanji. I think it's enough. A simple one. Okay. या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः।
या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधा रूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः. One who is the form of Shakti, power, yeah, power to do. And in the form of Trishna, Trishna is thirst. Next one will come Kshuddha, hunger. She alone is the form of, in all the beings, who are Namaskara. So everything is Ishwari, Ishvara, Sarvatma Bhava. Please chant. या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः. Shanti is Shama, Titiksha, tolerance, enduring. The one who in the form of forbearance in all the beings. Jati, Jati referring to the genus, that is origin, Jati species. And Lajja, modesty. And Shanti, Shanti, tranquility, peace. Thus one who is in the form of all these things, all the beings. Namaskara. Please do. या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः
या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः. The one who is in the form of Shraddha. Shraddha we know. Shastreshu Guruvakyeshu Vishwasa Shraddha. That is the definition Acharya gives. Kanti. Kanti is from the Kam Dhatu. Kam Kantihi attraction. Kanti is Tirunelveli. What's the name? Nallayapur and Kantimati. कान्तिमति Kanti. That is Kanti. कान्तिमति Kantimati, not Gandhimati. Huh? Kanti. कान्ति Kanti. The one who has Buddhi, Mati is Kanti, is very lovely, pleasant. So Kanti Rupaha. Like Saraswati Namastutyam Varde Kamarupini, form of pleasant looking. So Lakshmi, then Lakshmi Rupena in the form of prosperity. Lakshmi stands for all the fortunes, prosperities. To her Namaskara.
Okay, please do. या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। Vritti Rupa, Vritti has got many meanings. Vritti can mean Pratyaya. Vritti also can mean commentary, Vritti, like Rashika Vritti, etc. Vyakarana we say. Or Vritti means function, action also. So here Vritti can take it as activity. One who is the form of all the actions. The action means the Shakti is involved. Because Shakti, therefore Vritti can take action. Smriti is that is the action. Therefore, Vritti, if you take Manasa Vritti, the action of the mind or body, sense organs. The Smriti means it is of the mind. So Smriti is memory. That's why Smaryate it is Smriti. Purana, etc. they call Smriti. Recollected from what has been heard, retained. That is the memory. Daya is compassion. Tushti is Tripti. Content. She is the form of all this. Is that. Sundaraj. Sorry. या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता
या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः Last three only. 77. Up to the beginning. या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः
या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः अधिष्ठात्री अधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः अधिष्ठात्री या दीर्घ not rasva. ष्ठात्री या सारी या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां चाकुलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्त्यै देव्यै नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्त्यै देव्यै नमो नमः So she is in the form of Matra Rupena Samsita, in the form of mother, the form of Bhranti. Bhranti is Brahma, delusion. And she is Indriyana Adhishthatri. She is the Adhishthatri, presiding over all the sense organs. And Akhileshu Bhuteshu Satatam Vyapti Devi. She is the one pervading all the beings. Vyapti is pervading, pervasion. She pervades all the beings. To her, Namaskara. 78 shloka also Namaha is that we will do. Last one. 88 shloka. 77. We will stop here. Om Purnamadah Purnamidham Purnat Purnamudachyate Purnasya Purnamadhaya Purnamevavashishyate Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om Yadaksharapadabhrashtam Matrahinam tu yadbhave Tatsarvam Kshamyatam Devi Prasida Parameshwari Om Tatsat Sarvam Brahmarpणमस्तु धन्यवादः हरि ओम जी धन्यवादः शरण्जी धन्यवाद